सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्युम् यमामृतात् उग्रम् वीरम् महाविष्णुम् जलध्वम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्युम् यमामृतात् उग्रम् वीरम् महाविष्णुम् जलध्वम् सर्वतोमुखम् नरसिंहम् भीषणम् भद्रम् मृत्युम् यमामृतात् उग्रम् वीरम् महाविष्णुम् जलध्वम् सर्वतो नरसिंहम् भीषणम् भद्रम् मृत्युम् यमामृतात् उग्रम् वीरम् महाविष्णुम् जलध्वम् सर्वतोमुखम् नरसिंहम् गणपति मम सर्व ऐश्वर्यम् आनन्दम् आह्लादम् मनोवाञ्छिता कामना सिद्धिम् देहे प्रायच्च स्वाहा ॐ ऐं ह्रीं श्रीं क्रीं नमो राजमातङ्गिनि मम वाञ्छित उद्योगम् अतिशीघ्रम् देहे प्रायच्च स्वाहा ॐ ऐं ह्रीं श्रीं क्रीं नमो राजमातङ्गिनि मम वाञ्छित उद्योगम् अतिशीघ्रम् देहे प्रायच्च स्वाहा ॐ ऐं ह्रीं श्रीं क्लीं नमो राजमातङ्गिनि मम वाञ्छित उद्योगम् अतिशीघ्रम् देहे प्रायच्च स्वाहा ॐ ऐं ह्रीं श्रीं क्लीं वरवरद सर्वजनमेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनमेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनमेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनमेव समानय स्वाहा ॐ श्रीं ह्रीं